नमस्कार। भगवान सांब सदाशिव जी का यह अघोर कवचम सभी संकटों से रक्षा प्रदान करता है। आइए आज के इस वीडियो में हम अघोर कवचम का पाठ करते हैं। अघोर मूर्ति कवचम। ओम श्री गणेशाय नमः। ओम श्री अघोर भैरवाय नमः। भैरवी उवाच भगवन् करुणाम्भोधे शास्त्राम्भो निधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन् मनसिष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहं। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभं। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परं। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरवऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। क्ष्मीं बीजं क्ष्मां शक्तिः क्षमः कीलकं। श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्रीमेघोरो ललाटकम्। ह्रीं घोरो मेवतां नेत्रे क्लीं घोरो मेवताच्छति। सौहतरेभ्यो वताङ्गडौक्षीनासां पातु सर्वतः छं। मुखं पातु मे सर्वो अघोरः सर्वो वताङ्गलं। घोरश्च मेवतात स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः क्वच्छिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे घोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु। कटिं मे मृतमूर्तिश्च मेढ्रोऽभ्यान्नीलकण्ठकः। ऊरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरवः। प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः। आग्नेयामग्निरव्यान्मां नैऋत्यां नित्यचेतनः। वायव्यां रौद्ररूपो व्यादैशान्यां कालशासनः। ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः। दशदिक्षु सदा पायाद्देवः कालाग्निरुद्रकः। अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः। जलादौर्वामुखः पातु पथि मां शङ्करोऽवतु। निषण्डं योगधेयो व्याद्गच्छन्तं वायुरूपभृत्। गृहे सर्वः सदा पातु बहिः पायादृषध्वजः। सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः। रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि। द्यूते मारीभये राष्ट्रे प्रलये वादिनाकुले। अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः। घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे। सर्वतः सर्वेभ्यो भोजनावसरे वतु। नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः। सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषु। हं यं रं लं वं शं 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 हं लं छः अघोरकः। अघोरास्त्राय फट् पातु अघोरो मां स भैरवः। विस्मारितं च यतस्थानं स्थलं यन्नामवर्जितं। तत्सर्वं मामघोरोऽव्यान्
मामथाघोरः स भैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकम् तत्सर्वं पातु मे नित्यम् अघोरो माथघोरकः स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ श्रीं ह्रीं क्लीं सौः क्ष्मं पातु नित्यं मां श्री अघोरकः इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यञ्च कवचं गुह्यमीश्वरी अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु परं श्रीमहिमानञ्च शृणु चास्य सुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृध्नुः पठेदिदं सदीक्षितम् इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे केवलेन सुभक्ष्ये च धारयेन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्याजपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत् भैरवी उवाच भगवन् करुणाम्भोधे शास्त्राम्भोनिधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती यत्किञ्चिन् मनसिष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहं देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभं शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परं रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने अस्य श्री अघोरकवचस्य महाकालभैरवऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता क्ष्मीं बीजं क्ष्मां शक्तिः क्षमः कीलकं श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्रीमेघोरो ललाटकम् ह्रीं घोरो मेवतां नेत्रे क्लीं घोरो मेवताच्छति सौहतरेभ्यो वताङ्गडौक्षीनासां पातु सर्वतः छं मुखं पातु मे सर्वो अघोरः सर्वो वताङ्गलम् घोरश्च मेवतात स्कन्धौ हस्तौ ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः क्वच्छिं प्रज्वलरुद्रकः पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे घोररूपभृत् शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु कटिं मे मृतमूर्तिश्च मेढ्रोऽभ्यान्नीलकण्ठकः ऊरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः
जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान् अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान्मे घोरभैरवः प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः आग्नेयामग्निरव्यान्मां नैऋत्यां नित्यचेतनः वायव्यां रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दशदिक्षु सदा पायाद्देवः कालाग्निरुद्रकः अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः जलादौर्वामुखः पातु पथि मां शङ्करोऽवतु निषण्डं योगधेयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वः सदा पातु बहिः पायादृषध्वजः सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारीभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे सर्वतः सर्वसर्वेभ्यो भोजनावसरे वतु नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषु हं यं रं लं वं शं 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 हं लं छः अघोरकः अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मारितं च यतस्थानं स्थलं यन्नामवर्जितं तत्सर्वं मामघोरोऽव्यान् मामथाघोरः सभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वसर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं सौः क्षमं पातु नित्यं मां श्री अघोरकः इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यञ्च कवचं गुह्यमीश्वरी अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु परं श्रीमहिमानञ्च शृणु चास्य सुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृध्नुः पठेदिदं सदीक्षितम् इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे केवलेन सुभक्ष्ये च धारयेन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्याजपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः
इति श्रीदेवदेवेशि अघोरकवचं स्मरेत्। गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत्। भैरवी उवाच भगवन् करुणाम्भोधे शास्त्राम्भो निधिपारग। पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन् मनसिष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहं। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभं। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परं। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरवऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। क्ष्मीं बीजं क्ष्मां शक्तिः क्षमः कीलकं। श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्रीमेघोरो ललाटकम्। ह्रीं घोरो मे वतां नेत्रे क्लीं घोरो मे वताच्छति। सौहतरेभ्यो वताङ्गडौक्षीनासां पातु सर्वतः छं। मुखं पातु मे सर्वो अघोरः सर्वो वताङ्गलम्। घोरश्च मे वतात स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः क्वच्छिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे घोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु। कटिं मे मृतमूर्तिश्च मेढ्रोऽव्यान्नीलकण्ठकः। ऊरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरवः। प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो व्याद्युत्तरे अथर्ववेदकः। आग्नेयामग्निरव्यान्मां नैऋत्यां नित्यचेतनः। वायव्यां रौद्ररूपो व्यादैशान्यां कालशासनः। ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः। दशदिक्षु सदा पायाद्देवः कालाग्निरुद्रकः। अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः। जलादौर्वा मुखः पातु पथि मां शङ्करोऽवतु। निषण्डं योगधेयो व्याद्गच्छन्तं वायुरूपभृत्। गृहे सर्वः सदा पातु बहिः पायादृषध्वजः। सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः। रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि। द्यूते मारीभये राष्ट्रे प्रलये वादिनाकुले। अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः। घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे। सर्वतः सर्वेभ्यो भोजनावसरे वतु। नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः। सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषु। हं यं रं लं वं शं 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 हं लं छः अघोरकः। अघोरास्त्राय फट् पातु अघोरो मां स भैरवः। विस्मारितं च यतस्थानं स्थलं यन्नामवर्जितं। तत्सर्वं मामघोरोऽव्यान् मामथा घोरः स भैरवः। भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकं। तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः।
स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ श्रीं ह्रीं क्लीं सौः क्ष्मं पातु नित्यं मां श्री अघोरकः। इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यञ्च कवचं गुह्यमीश्वरी अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु। परं श्रीमहिमानञ्च शृणु चास्य सुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृध्नुः पठेदिदं सदीक्षितम् इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे केवलेन सुभक्ष्ये च धारयेन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्या कीर्तिर्धनारोग्य लक्ष्मीवृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत्। भैरवी उवाच भगवन् करुणाम्भोधे शास्त्राम्भोनिधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती यत्किञ्चिन् मनसीष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहं। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभं शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परं रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरवऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता क्ष्मीं बीजं क्ष्मां शक्तिः क्षमः कीलकं श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्रीमेघोरो ललाटकं ह्रीं घोरो मे वतां नेत्रे क्लीं घोरो मे वताच्छति सौहतरेभ्यो वताङ्गडौक्षीनासां पातु सर्वतः छं मुखं पातु मे सर्वो अघोरः सर्वो वताङ्गलं घोरश्च मे वतात स्कन्धौ हस्तौ ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः क्वच्छिं प्रज्वलरुद्रकः पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे घोररूपभृत् शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु कटिं मे मृतमूर्तिश्च मेढ्रोऽभ्यान्नीलकण्ठकः ऊरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान् अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु
शिरसः पादपर्यन्तं पायान्मे घोरभैरवः प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदो व्याद्युत्तरे अथर्ववेदकः आग्नेयामग्निरव्यान्मां नैऋत्यां नित्यचेतनः वायव्यां रौद्ररूपो व्यादैशान्यां कालशासनः ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः दशदिक्षु सदा पायाद्देवः कालाग्निरुद्रकः अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः जलादौर्वा मुखः पातु पथि मां शङ्करोऽवतु निषण्डं योगधेयो व्याद्गच्छन्तं वायुरूपभृत् गृहे सर्वः सदा पातु बहिः पायादृषध्वजः सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि द्यूते मारीभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे सर्वतः सर्वसर्वेभ्यो भोजनावसरे वतु नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषु हं यं रं लं वं शं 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 हं लं छः अघोरकः अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मारितं च यतस्थानं स्थलं यन्नामवर्जितं तत्सर्वं मामघोरोऽव्यान् मामथा घोरः सभैरवः भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वसर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं सौः क्षमं पातु नित्यं मां श्री अघोरकः इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यञ्च कवचं गुह्यमीश्वरी अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु परं श्रीमहिमानञ्च शृणु चास्य सुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृध्नुः पठेदिदं सदीक्षितम् इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे केवलेन सुभक्ष्ये च धारयेन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्यलक्ष्मीवृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्याजपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत् भैरवी उवाच भगवन् करुणाम्भोधे
शास्त्राम्भो निधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन् मनसिष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहं। देवी उवाच अघोरस्य महादेव कवचं देवदुर्लभं। शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच अघोरकवचं वक्ष्ये महामन्त्रमयं परं। रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरवऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता। क्ष्मीं बीजं क्ष्मां शक्तिः क्षमः कीलकं। श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्रीमेघोरो ललाटकम्। ह्रीं घोरो मे वतां नेत्रे क्लीं घोरो मे वताच्छति। सौहतरेभ्यो वताङ्गडौक्षीनासां पातु सर्वतः छं। मुखं पातु मे सर्वो अघोरः सर्वो वताङ्गलम्। घोरश्च मे वतात स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः क्वच्छिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे घोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु। कटिं मे मृतमूर्तिश्च मेढ्रोऽभ्यान्नीलकण्ठकः। ऊरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरवः। प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो व्याद्युत्तरे अथर्ववेदकः। आग्नेयामग्निरव्यान्मां नैऋत्यां नित्यचेतनः। वायव्यां रौद्ररूपो व्यादैशान्यां कालशासनः। ऊर्ध्वो व्यादूर्ध्वरेताश्च पाताले परमेश्वरः। दशदिक्षु सदा पायाद्देवः कालाग्निरुद्रकः। अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः। जलादौर्वा मुखः पातु पथि मां शङ्करोऽवतु। निषण्डं योगधेयो व्याद्गच्छन्तं वायुरूपभृत्। गृहे सर्वः सदा पातु बहिः पायादृषध्वजः। सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः। रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि। द्यूते मारीभये राष्ट्रे प्रलये वादिनाकुले। अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः। घोरघोरतरेभ्यो मां पायान्मन्मथ सङ्गरे। सर्वतः सर्वेभ्यो भोजनावसरेऽवतु। नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः। सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषु। हं यं रं लं वं शं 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 हं लं छः अघोरकः। अघोरास्त्राय फट् पातु अघोरो मां स भैरवः। विस्मारितं च यतस्थानं स्थलं यन्नामवर्जितं। तत्सर्वं मामघोरोऽव्यान् मामथाघोरः स भैरवः। भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकम्। तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः। स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः। सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः।
ॐ श्रीं ह्रीं क्लीं सौः क्षमं पातु नित्यं मां श्री अघोरकः इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदातव्यमवाच्यञ्च कवचं गुह्यमीश्वरी अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा अदीक्षिताय शिष्याय पुत्राय शरजन्मने न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु परं श्रीमहिमानञ्च शृणु चास्य सुवर्मणः अदीक्षितो यदा मन्त्री विद्यागृध्नुः पठेदिदम् सदीक्षितम् इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये पठेत् कवचराजेन्द्रं मन्त्री विद्यानिधिं प्रिये सर्वं तत्प्रशमं याति भयं कवचपाठनात् रजः सत्त्वतमो रूपमघोरकवचं पठेत् वाञ्छितं मनसा यद्यत्तत् प्राप्नोति साधकः कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे केवलेन सुभक्ष्ये च धारयेन्मूर्ध्नि वा भुजे यद्यदिष्टं भवेत् तत्तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्य लक्ष्मीवृद्धिर्न संशयः जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्याजपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशि अघोरकवचं स्मरेत् गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे विश्वसारोद्धारे तन्त्रे घोरसहस्रनामाख्ये श्री अघोरकवचं संपूर्णम्। यह अघोर कवच भगवान सांब सदाशिव का बहुत ही प्रभावशाली स्तोत्र है। इस स्तोत्र का नित्य पाठ श्रवण करने से सभी प्रकार की किए कराए एवं नकारात्मक शक्ति से छुटकारा प्राप्त होता है। आप इस पाठ को श्रवण करें अथवा इसका पाठ करें और इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें और यदि चैनल में नए हैं तो वीडियो की आगामी सूचना पाने के लिए बेल आइकन के बटन को दबाएं। मिलते हैं आगामी वीडियो में। हर हर महादेव।